श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डं नवमः सर्गः। मन्तराधुर्बोधनेन विकृतहृदया कैकेयी रामनिर्वासनपूर्वकं भरताभिषेचनं प्रतिज्ञाय मन्तरां प्रत्येव तस्मिद्युपायं पप्रच्छ। मन्तरा दैवासुरसङ्ग्राम सङ्ग्रामम् उपन्यस्य तत्समये दशरथात् सम्पादितवरयो रामप्रवासन भरताभिषेचन संसिद्धिं प्रदर्श्य तद्वरणे कैकेयीं चोदयामास। कैकेय्यपि मन्तरामभिप्रशस्याभरणान् उन्मुच्य क्रोधागारक्षित क्षितिम् अधिशिष्ये। एवमुक्ता तु कैकेयी क्रोधेन ज्वलितानना दीर्घमुष्णं विनिश्वस्य मन्तरामिदमब्रवीत्। अद्य राममितक्षिप्रं वनं प्रस्थापयाम्यहं। यौवराजेन भरतं क्षिप्रमद्याभिषेचये। इदं त्विधानीं सम्पश्य केनोपायेन साधये भरत प्राप्नुयाद् राज्यं न तु रामः कथञ्चन। एवमुक्ता तु सा देव्या मन्तरा पापदर्शिनी रामार्थमुपहिंसन्ती कैकेयीमिदमब्रवीत्। हन्तेदानीं प्रपश्य त्वं कैकेयी श्रूयतां वचः। यथा ते भरतो राज्यं पुत्रः प्राप्स्यसि केवलम्। किं न स्मरसि कैकेयी स्मरन्ती वा निगूहसे। यदुच्यमानमात्मार्थं मत्तस्त्वं श्रोतुमिच्छसि। मयोच्यमानं यदि ते श्रोतुं छन्दो विलासिनी। श्रूयतामभिधास्यामि श्रुत्वा चैतद्विधीयताम्। श्रुत्वैवं वचनं तस्या मन्तरायास्तु कैकेयी किञ्चिदुत्थाय शयनात् स्वास्तीर्णाधित इदमब्रवीत्। कथयस्व ममोपायं केनोपायेन मन्तरे भरत प्राप्नुयाद् राज्यं न तु रामः कथञ्चन। एवमुक्ता तदा देव्या मन्तरा पापदर्शिनी रामार्थ उपहिंसन्ती कैकेयीमिदमब्रवीत्। पुरा देवासुरे युद्धे सह राजशिभिः पतिः आगच्छत्वा तु वामुपादाय देवराजस्य साह्यकृत्। दिशामास्थाय कैकेयी दक्षिणां दण्डकान् प्रति वैजयन्तमिति ख्यातं पुरं यत्र तिमिध्वजः सशंभर इति ख्यात शतमायो महासुरः। ददौ शक्रस्य संग्रामं देवसङ्घैरनिन्दितः। तस्मिन् महति संग्रामे पुरुषान् शतवीक्षतान् रात्रौ प्रसुप्तान् घ्नन्ति स्म। तरसापास्य राक्षसाः रात्रौ प्रसुप्तान् घ्नन्ति स्म तरसापास्य राक्षसाः। तत्राकरोन्महायुद्धं राजा दशरथस्तदा असुरैश्च महाबाहुशत्रैश्च शस्त्रैश्च शकलीकृतः। अपवाह्य त्वया देवी सङ्ग्रामान् नष्टचेतनः। तत्रापि विक्षतशस्त्रैः प्रतिस्ते रक्षितस्त्वया। तुष्टेन तेन दत्तौ ते द्वौ वरौ शुभदर्शने सत्त्वयोक्तिः त्वयोक्तिः पतिर्देवे यदिच्छेयं तदा वरं गृह्णीयां तु तदा भक्तस्तदेत्युक्तं महात्मना। अनभिज्ञा ह्यहं देवी त्वयैव कथितं पुरा। कथैषा तव तु स्नेहान् मनसा धार्यते मया। रामाभिषेकसम्भारान् निगृह्य विनिवर्तय।
याचस्व भर्तारं भरतायाभिषेचनं प्रव्राजनं च रामस्य वर्षाणि च चतुर्दश हि वर्षाणि रामे प्रव्राजिते वनं प्रजाभावगतस्निघः स्थिरः पुत्रो भविष्यति क्रोधागारं प्रविषाद्य क्रुद्धो वाष्पतेः सुते श्रेष्वानन्तः अनन्तर्हितायां त्वं भूमौ मलिनवासिनी मा स्मैनं प्रत्युदीक्षेथा मा चैनमभिभाषताः रुदन्ती पार्थिवं दृष्टा जगत्यां शोकलालसा दयिता त्वं सदा भर्तुरत्र मे नास्ति संशयः त्वत्कृते च महाराजो विषेदपि हुताशनं न त्वां क्रोधयितुं शक्तो न क्रुद्धां प्रत्युदीक्षितुं तव प्रियार्थं राजा तु प्राणानपि परित्यजेत् निहति क्रमितुं शक्रस्तव वाक्यं महीपतिः मन्दस्वभावे बुद्ध्यस्व सौभाग्यबलमात्मनः मणिमुक्तसुवर्णानि रत्नानि विविधानि च तद्या दशरथो राजा मास्मत्तेषु मनः कृताः यौ तौ देवासुरे युद्धे वरौ दशरथौ ददौ तौ स्मारय महाभागे सोऽर्थो नत्वा क्रमेदति यदा तु ते वरं दद्यात् स्वयं उत्थाप्य राघवः व्यवस्थाप्य महाराजं त्वमिमं वृणुयावरम् रामप्रव्रजनं दूरं नववर्षाणि पञ्च च भरतः क्रियतां राजा पृथिव्यां पार्थिवर्षभ चतुर्दश हि वर्षाणि रामे प्रव्राजिते वनं रूढश्च कृतमूलश्च शेषं स्थास्यति ते सुतः रामप्रव्राजनं चैव देवी याचस्व तं वरम् एवं सेत्स्यन्ति पुत्रस्य सर्वार्थास्तव कामिनी एवं प्रव्राजितश्चैव रामो रामो भविष्यति भरतश्च गता मित्रस्तव राजा भविष्यति येन कालेन रामश्च वनात् प्रत्यागमिष्यति अन्तर्बहिश्च पुत्रस्ते कृतमूलो भविष्यति सङ्गृहीतमनुष्यश्च सुहृद्भिः साकमात्मवान् प्राप्तकालं नु मन्येऽहं राजानं वीतसाध्वसा रामाभिषेकसङ्कल्या सङ्कल्पान् निगृह्य विनिवर्तय अनर्थमर्थरूपेण ग्राहिता सा ततस्तया हृष्टा प्रतीता कैकेयी मन्तरामिदमब्रवीत् सा हि वाक्येन कुब्जाया किशोरीवोत् पथं गता कैकेयी विस्मयं प्राप्य परं परमदर्शना प्रज्ञां ते नावजानामि श्रेष्ठे श्रेष्ठभिधायिनी पृथिव्यामसि कुब्जानामुत्तमा बुद्धिनिश्चये त्वमेव तु ममार्थेषु नित्ययुक्ता हितैषिणी नाहं समवबुद्धेयं कुब्जे राज्ञश्चिकीर्षितं सन्ति दुःसंस्थिताः कुब्जे वक्राः परमपापिकाः त्वं पद्ममिव वातेन सन्नता प्रिय दर्शनाम् उरस्थेऽभिनिष्टि निविष्टं वै यावत्स्कन्धात् समुन्नतम् अधस्ताच्छोदरं शान्तं सुनाभाविव लज्जितं प्रतिपूर्णं च जघनं सुपीनौ च पयोधरौ विमलेन्दुसमं वक्त्रं महोराजसिमन्तरे जघनं तव निर्मृष्टं रशनादाम भूषितं जङ्गे भृशमुपन्यस्ते पादौ च व्यायतावुभौ
त्वमायताभ्यां सखिभ्याम् अन्तरे क्षौमवासिनी अग्रतो मम गच्छन्ति राजसेतीव शोभने आसन्त्या शम्भरे माया सहस्रमसुराधिपे हृदये ते निविष्ठास्ता भूयश्चान्या सहस्रशः तदेव स्थगु यद्दीर्घं रतगो न विमिवायतम् मतयश् क्षत्रविद्याश्च मायाश्चात्र वसन्ति ते अत्र तेऽहं प्रमोक्ष्यामि मालां कुब्जे हिरण्मयीम् अभिषिक्ते च भरते राघवे च वनं गते जात्येन च सुवर्णेन सुनिष्ठप्तेन सुन्दरी लब्धार्ता च प्रतीता च लेपयिष्यामि ते स्थगु मुखे च तिलकं चित्रं जातरूपमयं शुभं कारयिष्यामि ते कुब्जे शुभान्याभरणानि च परिघाय शुभे वस्त्रे देवतेव चरिष्यसि चन्द्रमाह्वयमानेन सुखेन प्रतिमानना गमिष्यसि गतिं मुख्यां गर्वयन्ति द्विषज्जने तवापि कुब्जा कुब्जाया सर्वाभरणभूषिताः पादौ परिचरिष्यन्ति यथैव त्वं सदा मम इति प्रशस्यमाना सा कैकेयीमिदमब्रवीत् शयानं शयने शुभ्रे वेद्यमग्निशिखामिव गते दहे सेतुबन्धो न कल्याणी विधीयते उत्तिष्ठ कुरु कल्याणं राजानमनुदर्शय तथा प्रोत्साहिता देवी गत्वा मन्तरया सह क्रोधागारं विशालाक्षी सौभाग्यमदगर्विता अनेकशतसाहस्रं मुक्ताहारं वराङ्गना अवमुच्य वराः वरार्हाणि शुभान्याभरणानि च तदा हेमोपमा तत्र कुब्जा वाक्यवशङ्गता संविश्य भूमौ कैकेयी मन्तरामिदमब्रवीत् इह वा मामृतां कुब्जे नृपाया वेदयिष्यसि वनं तु राघवे प्राप्ते भरत प्राप्स्यते क्षितिं सुवर्णेन न मे ह्यर्थो न रत्नैर्न भोजनैः एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते अतो पुनस्तां महिषी महीक्षितो वचोभिरस् ्यर्थमहापराक्रमैः उवाच कुब्जा भरतस्य मातरं हितं वचो राममुपेत्य चाहितं प्रपत्स्यते राज्यमिदं हि राघवो यदि ध्रुवं त्वं ससुता च तप्स्यसे ततो हि कल्याणि यतस्व तत्तथा यथा श्रुतस्ते भरतोऽभिषेक्ष्यते यथा यथातिविद्धा महर्षातिकुब्जया समाहता वागीशुभिर्मुहुर्मुहुः विधाय हस्तौ हृदयेति विस्मिता शशंस कुब्जां कुपिताः पुनः पुनः ययस्य वा मां विषयं गतामितो निशम्य कुब्जे प्रतिवेदयिष्यसि वनं गते वा सुचिराय राघवे समृद्धकामो भरतो भविष्यति अहं हि नैवास्तरणानि च स्नजो न चन्दनं नाञ्जनपानभोजनं न किञ्चिदिच्छामि न चेह जीवनं न चेदितो गच्छति राघवो वनम् अतैव मुक्त्वा वचनं सुदारुणं निधाय सर्वाभरणानि भामिनी असंस्कृता मात्सरणेन मेदिनीं तदा दिशिष्ये पतितेव किन्नरी उदीर्ण संभत मोवृताना तदावमुक्तोत्तम माल्यभूषणा नरेन्द्रपत्नी विमना बभूव सा तमोवृता झौरिव मन्नतारगा इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे नवमः सर्गः